सम्यक् कलिकृता किल मलापनोदनपटुतरे श्रीमद्भागवते महापुराणे आद्यकथानुवादः तत्पूर्वं किञ्चित् पूर्वकथानुवादः हरये नमः। एवं हरे नमः। सर्वाणि कर्माणि हि अकर्तुः अजनस्य च वर्णयन्ति स्म कवयः वेदगुह्यानि हृत्पतेः। एवं जन्मानि कर्माणि हि अकर्तुः, यद्यपि एवं जन्मानि कर्माणि वर्णयन्ति स्म कवयः वेदगुह्यानि हृत्पतेः इति वर्तते। अस्य अर्थः कः? एवं जन्मानि कर्माणि भगवतः यद्यत् अवताराः सन्ति अवताराणां विषये, तदपि तथा कर्मणां विषये कवयः वर्णयन्ति इति। अर्थात् यद्यपि सः यद्यपि भगवतः जन्म नास्ति, भगवतः भगवान् उत्पन्नः इति नोच्यते कुत्रापि, उत्पत्तिः नास्ति। अस्माकं यथा जीवस्य देहसंयोगेन अस्माकं यथा उत्पत्तिरस्ति, तथा भगवतः उत्पत्तिः नास्ति। अतः किमुच्यते अस्माभिः? अवततार इति उच्यते। अवतारः, भगवदवतारः। अवतारः नाम किम्? अवतरणम् अवतारः। अर्थात् वैकुण्ठलोके वर्तते सः, भूमिं प्रति आगच्छति। भूमौ प्रकटयामास, भूमौ हरिः स्वं रूपं प्रकटयति। अतः आविर्भावः इत्युच्यते, प्रादुर्भावः इत्युच्यते। अनन्तरं किमुच्यते? तस्य अवतारः इत्युच्यते, जन्म इति नोच्यते। अतः एवं जन्मानि कर्माणि, यद्यपि जन्मशब्दः अवतारार्थकः अत्र, एवं यद्यपि भगवतः किं कर्म वर्तते भोः, अस्माकं कर्म वर्तते। भगवतः किमपि वेदविहितं कर्म नास्ति, यद्यपि कर्मरहितः भगवान् अथापि कर्म करोति। एवं किल पद्मावती? एवं किल त्रिविक्रमः? गीतायां तथैव उक्तं किल, न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन, येषु किञ्चन। नानवाप्तमाप्तव्यं वर्त एव च कर्मणि इति वदति। न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन, लोके त्रिषु लोकेष्वपि मम इदं कर्तव्यम् इति किञ्चिदपि नास्ति। अथापि अहं यथा पामरैः जनैः यथा क्रियते तद्वदेव अहमपि किञ्चित् कर्म करोमि। कुतः करोमि अहम् इति चेत् अन्यान् ग्राहयितुम्, अर्थात् अन्यैरपि प्रतिदिनं कर्म करणीयम् इति प्रदर्शयितुम् इति बोधयितुम् अनुग्राहयितुम् अहं कर्म करोमि। यद्यपि अनेन कर्मणा मम नानवाप्तमवाप्तव्यम् अवाप्तव्यं किञ्चित् नास्ति, अनवाप्तम् इति नास्ति, अस्माकं तथा वर्तते। भगवानेव सर्वं ददाति, आप्तकामस्य कास्पृहा इति श्रुतिः वदति। सः आप्तकामः, यः कोऽपि कामः अनवाप्तः इति भगवतः नास्ति, अतः कर्मरहितः भगवान्। एवञ्च कवयः वेदगुह्यानि जन्मानि कर्माणि हृत्पतेः वर्णयन्ति। हृत्पतेः इत्यस्य अर्थः कः? अन्तर्यामिणः। सः अन्तर्यामी वर्तते, अस्माकं अन्तः अयमेव तिष्ठति भगवान् हरिः, अन्तर्यामिणः। सर्वेषां हृदयानां पतिरस्ति, स्वामी अस्ति सः। तादृशस्य भगवतः
జన్మాని కర్మాణి చ కవయః వేదగుహ్యాని వేదేషు బోధితాని తాని కర్మాణి జన్మాని చ కవయః వర్ణయంతి. యద్యపి తదే ఉచ్యతే అకర్తుః అజనస్య చ. అకర్తుః కిమపి కర్మ న కరోతి సః, అజనస్య ఉత్పత్తిర్నాస్తి, తథాపి తస్య అవతారం తే వర్ణయంతి ఇత్యర్థః. తదే ఉచ్యతే అకర్తుః, అర్థాత్ అకర్తః కదా కుతః, అకర్త ఇది కుతః ఉచ్యతే, సర్వం కార్యం కరోతి కిల, ఏం చేత్ కర్తా భవతి కిల ఇది చేత్, నైవ ఫలస్నేహరహితత్వాత్ సహ అకర్త ఇది ఉచ్యతే. కర్తృత్వం నామ కిం? క్రియాజన్య ఫలశాలిత్వం కర్తృత్వం ఇది వ్యాకరణ సూత్రే ఉక్తం. స్వతంత్రకర్త ఇది సూత్రం వర్తతే. కర్తృత్వం నామ కిం? క్రియాజన్య ఫలశాలిత్వం కర్తృత్వం. రామః ఫలం ఖాదతి, రామః ఫలం ఖాదతి, కర్తా కః అత్ర? రామః. రామస్య కర్తృత్వం కుతః? క్రియాజన్య ఫలశాలిత్వం. కా క్రియా అత్ర? ఖాదనక్రియ. ఖాదనక్రియాజన్యం ఫలం కిం? తృప్తి. తాదృశ ఫల ఆశ్రయత్వం రామే వర్తతే, అతః క్రియాజన్య ఫలాశ్రయత్వం కర్తా భవతి, సహ కర్తా భవతి. పరంతు కిమపి ఫలం నాపేక్షితం కిల భగవత, అతః క్రియాజన్య ఫలశాలిత్వం కర్తృత్వం ఇది యత్ కర్తృత్వం అస్మాకం ప్రతి యత్ కర్తృత్వం ఉచ్యతే తాదృశ కర్తృత్వం భగవతః నాస్తి, అతః సహ అకర్త ఇది ఉచ్యతే. నాతం వా స్వతంత్రరూపేణ స్వాభావికేన క్రీడారూపేణ సర్వం కర్మ కరోతి, అతః యద్యపి సహ కర్త అథాపి ఫలస్నేహరహితత్వాత్ ఫలాశ్రయత్వ అభావాత్ సహ అకర్త ఇత్యుచ్యతే. ఏవమపి జన్మరహితః కర్మరహితః తథాపి తదంతర్యామినః అనుగ్రహాదేవ వేద సంప్రదాయేన జ్ఞానినః తత్సర్వం విజ్ఞాయ వర్ణయంతి జన్మాని కర్మాణి చ. అర్థాత్ భగవతః ఏ వ్యాపారస్సంతి అవతారేషు తాన్ వ్యాపారాన్ తే కవయః వర్ణయంతి ఇది ఉచ్యతే. అనంతరం ఏవం జన్మాని కర్మాణి హి అకర్తుః అజనస్య చ వర్ణయంతి స్మ కవయః వేదగుహ్యాని హృత్పతేః. అనంతరం కిం ఉచ్యతే? అనంతరం సవా ఇదం విశ్వం అమోఘలీలః సృజతి అవతి అత్తి న సజ్జతే అస్మిన్ భూతేషు చ అంతర్హితః ఆత్మతంత్రః షడ్వర్గికం జిఘ్రతి షడ్గుణేశః ఇతి ఉచ్యతే. సహ షడ్గుణేశః, భగవాన్ కథమస్తి షడ్గుణేశః, షడ్గుణానాం సహ ఈశః భవతి. షడ్గుణాః కే? ధర్మస్య వీర్యస్య యశసః శ్రియః జ్ఞాన విజ్ఞానైవ షణ్ణాం భగ ఇతి ఇంగన ఇది వర్తతే. భగః భగవాన్ ఇత్యస్య భగ ఇత్యస్య అర్థక తదేవ షడ్గుణః. అథవా అన్య శ్లోకః వర్తతే, ఉత్పత్తించ వినాశం చ భూతానాం అగతిం గతిం వేత్తి విద్యాం అవిద్యాం చ షణ్ణాం భగ ఇతీరిణా ఇది వర్తతే. అథవా ఐశ్వర్యస్య సమగ్రస్య ధర్మస్య యశసః శ్రియః జ్ఞాన విజ్ఞానయోశ్చైవ షణ్ణాం భగ ఇతీంగనా ఇత్యపి అన్యః శ్లోకః వర్తతే. తత్ర శ్లోకేషు కశ్చన వ్యత్యాసః భవతి. అర్థాత్ షడ్గుణేషు సర్వే గుణాః అంతర్భూతాః ఏవంచ సర్వగుణేశః ఇత్యేవ అర్థః. ఏవంచ సహ షడ్గుణేశః షాడ్వర్గికం ఆత్మతంత్రః సహ సహ జీవ ఇవ అస్వతంత్రః న
किन्तु सः स्वतन्त्रः अनन्तरं भूतेषु च अन्तर्हितः सः कुत्र वर्तते भगवान् सर्वभूतेषु अन्तःस्थितः सर्वभूतान्तर्यामी कः एको देव सर्वभूतेषु गूढः सर्वव्यापी सर्वभूतान्तरात्मा साक्षी चेता केवलो निर्गुणश्च इति श्रुतिः वदति अतः सर्वभूतेषु अन्तर्हितो वर्तते भगवान् अन्तर्यामी रूपेण स्थितः कः भगवान् हरिः श्रीकृष्णः एव य आत्मनि तिष्ठन् आत्मनो अन्तरः यो यो जीवे तदपि वर्तते यः प्राणे तिष्ठन् प्राणादन्तरः यं प्राणो न वेद यस्य प्राणशरीरम् इति उच्यते तद्वदेव यो यः आत्मनि तिष्ठन् आत्मनोऽन्तरः यम् आत्मानं न वेद यम् आत्मान वेद इति वर्तते अतः जीवस्य अन्तः स्थित्वा जीवं प्रेरयति अन्तर्यामिरूपेण भगवान् एव सवायिदं विश्वम् अमोघलीलः इति वर्तते अमोघलीलः इत्यस्य अर्थः कः अमोघलीलः इत्यस्य अर्थः सत्यं तस्य लीलाः याः सन्ति सा लीलाः सर्वाः अपि लीलाः सत्यभूताः सन्ति मायारूपाः न इति उच्यते अनन्तरम् ऐश्वर्यादि षड्गुणपूर्णः सः अमोघलीलः विश्वं सृजति अवति अत्ति विश्वं सः सृजति अर्थात् सर्जनं करोति सृष्टिं करोति अवति अवरक्षणे इति धातुः अतः अवति रक्षति अनन्तरम् अत्ति अदन अदधातुः अदभक्षणे इति धातुः अतः अत्ति संहारं करोति च सज्जते अस्मिन् सज्जते च इति वर्तते सः अस्मिन् प्रपञ्चे सः सज्जते अस्मिन् न सज्जते इति वर्तते अर्थात् अस्मिन् एतत् सर्वं सृष्टिं करोति स्थितिं करोति संहारं करोति अथापि तत्र फले अस्य आसक्तिर्नास्ति अतः न सज्जते आसक्तिः नास्ति इत्यर्थः अनन्तरम् एवञ्च अर्थः अभूत् भूतेश्च अन्तर्हितः सर्वभूतेषु सः अन्तर्हितो वर्तते आत्मतन्त्रः आत्मतन्त्रः इत्यस्य स्वतन्त्रः वर्तते सर्वेषां हृदये सः तिष्ठति सर्वेषां हृदये स्थित्वा किं करोति इन्द्रियैः विषयाणां स्वाख्यं रसं सः अनुभवति यथा जीवः अस्वतन्त्रः सन् दुःखं स्वीकरोति दुःखमनुभवति जीवः तद्वत् भगवान् कदापि दुःखं नानुभवति अतः वेदेषु सः अभोक्ता इति उच्यते यद्यपि सारभोक् सः अभोक्ता इति कुतः उच्यते अभोक्ता इत्यस्य यथा जीवः एतस्मिन् शरीरे स्थित्वा दुःखमनुभवति तद्वत् भगवान् दुःखं न अनुभवति अतः अभोक्ता इति उच्यते स वा इदं विश्वममोघलीलः सृजत्यवत्यत्ति न सज्जते स्मन् भूतेषु च अन्तर्हित आत्मतन्त्रः षड्वर्गिकं जिघ्रति षड्गुणेशः षड्वर्गिकम् इत्यस्य अर्थः कः षड्भिः इन्द्रियैः विषयाणां सम्पर्केण यः अनुभवः भवति तत् षाड्वर्गिकं सः च अन्तर्हितः जिघ्रति षड्गुणेशः तत्र जिघ्रति स्वाक्यरसं सः अनुभवति इत्यर्थः स्वाक्यरसम् अनुभवति इत्यस्य अर्थः कः त्रिविक्रमः स्वाक्यरसम् अनुभवति इत्यस्य अर्थः कः मीन्स्
साख्य स्वाख्य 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 रसः नाम स्वरूपाख्य रसः एवम् अस्य इदानीं स्वाख्यरसम् अनुभवति इत्यस्य अर्थः कः भगवान् किं करोति इदानीम् अस्माभिः नैवेद्यं क्रियते किल भगवतं भगवन्तम् उद्दिश्य नैवेद्यं क्रियते किल निवेदनं क्रियते किल भोगचलान आप सब लोग नैवेद्यं कुर्वन्ति किल भगवन्तं प्रति कथं नैवेद्यकरणम् इति चेत् सः स्वाख्यरसं स्वीकरोति इति अस्माभिः चिन्तनं करणीयं तदेव नैवेद्यकरणं नाम अस्माभिः किं क्रियते किञ्चित् जलं स्वीकृत्य ॐ भूर्भुवः स्वः सत्यं त्वत्तेन प्रशंसामि ॐ प्राणाय स्वः ॐ अपानाय स्वः ॐ व्यानाय स्वः ॐ उदानाय स्वः ॐ समानाय स्वः ॐ ब्रह्मणे नमः इति आहुतयः तत्र प्रदास्यन्ते परंतु यद्यपि भगवान् किं स्वीकरोति वा प्राकृतम् अन्नं नैव स्वीकरोति वन डजन यू आर पुटिंग वन डजन बनानास टू देव नैवेद्य फॉर देव कृष्ण एंड ही नेवर ईट्स वन आल्सो स्वाख्य रसं पिबति अर्थात अस्माभिः नैवेद्य काले एवं चिंतनं करणीयम् एवं अनुचिन्तनीयम् किमिति एतेषु पदार्थेषु भगवतः कानि रूपाणि सन्ति आहार प्रत्येकम् आहारपदार्थेषु विभिन्नानि रूपाणि भवन्ति वासुदेवनु अन्नदळु नानाभगय भक्ष्य परमान्नदळु संकर्षण एवं वर्तते वासुदेवनु अन्नदळु अन्ने वासुदेवरूपं वर्तते भक्ष्य परमान्येषु संकर्षणः वर्तते एवं क्रमेण प्रति आहारं स्वीकृत्य तत्र तत्र किञ्चित् किञ्चित् भगवद्रूपं वर्तते अस्माभिः नैवेद्यं नाम किं निवेदनं क्रियते किल अस्माभिः कः पदार्थः नैवेद्यत्वेन कः पदार्थः तत्र निक्षिप्तः इति आलोच्य तत्र भगवतः इदं रूपं वर्तते तद्रूपम् एवं प्रतिमायाम् अन्तर्गतं यत् भगवतः श्रीकृष्णरूपं वर्तते तद्रूपञ्च अभिन्नं वर्तते इति अस्माभिः नैवेद्यकाले चिन्तनं करणीयम् तदेव नैवेद्यसमर्पणं नाम तथा अतः आहारपदार्थेषु किं किं रूपं वर्तते इति ज्ञातव्यं भवति ज्ञातं वा उपनिषत्सु सर्वमपि उक्तम् आमां ज्ञातं सुन्दरम् अनेक शताधिकानि रूपाणि सन्ति प्रत्येकं पदार्थेषु सूपे कश्चन किञ्चित् रूपं वर्तते पायसे किञ्चित् रूपं वर्तते अन्ने क्वथिते व्यञ्जने भक्ष्येषु विभिन्नभक्ष्येषु विभिन्नरूपाणि सन्ति भगवतः कानि रूपाणि सन्ति इति आलोच्य तद्रूपाणां तथा विग्रहे यद्रूपं वर्तते अन्तर्यामित्वेन तद्रूपञ्च समानमस्ति तदभिन्नं वर्तते इति अस्माभिः तदानीं चिन्तनं करणीयं तदेव नैवेद्यसमर्पणं नाम ज्ञातं वा तदेव स्वाख्यरसं सः पिबति अर्थात् अभेदत्वेन सोऽपि भगवान् चिन्तनं करोति इत्यर्थः हरे नमः गयमः सवायिदं विश्वमोगलीलः सृजत्यवत्यत्ति न सज्जतिस्मिन् भूतेषु चान्तर्हित आत्मतन्त्रः षड्वर्गिकं जिघ्रति षड्गुणेशः न चास्य कश्चिन्निपुणं विधातुः अवैति जन्तुः कुमनीश ऊतिं नामानि रूपाणि मनोवचोभिः सन्तन्वतो नटचर्याम् इवाग्नः एवं प्रसिद्धः श्लोकः एवं न चास्य कश्चिन्निपुणं विधातुः
अवैति जंतु कुमनीश ऊतिम इति वर्तते। अर्थात अस्य अर्थः कः इदानीम् अत्र एवम् उच्यते न चास्य कश्चन निपुणेन धातुः यः कोऽपि कश्चित् अत्र अस्य कश्चित् निपुणेन धातुः जन्तुः कुमनीशः ऊतिः ऊतीः इति वर्तते किल ऊतिम् इति वर्तते ऊतीः बहुवचने ऊतीः इति भवेत् ऊतिम् इति वर्तते अत्र अत्र एवमुच्यते यः मिथ्याज्ञानी भवति सः किं करोति मिथ्याज्ञानी भगवतः स्वरूपं न जानाति एवञ्च कश्चित् मिथ्याज्ञानी अर्थात् भगवत्स्वरूप अज्ञानात् सः किं करोति भगवत् भजनात् अवनस्मरणयोग्यानि रूपाणि सम्यक् तन्वतः विस्तारयतः मनोवचोभिः नामरूपात्मकं प्रपञ्चं सृजतः ज्ञातं वा रूपाणि सम्यक् तन्वतः बहूनि रूपाणि सः एव सृजति भगवान् स्वकीयानि रूपाणि सः भगवान् एव प्रकाशं करोति परन्तु कश्चित् मिथ्याज्ञानी किं करोति एतत् सर्वं न जानाति सः भगवान् किं करोति मनोवचोभिः प्रपञ्चं सृजतो वा नामरूपात्मकं प्रपञ्चं सः सृजति सतां भद्रं विधातुः निपुणं विधातुः निपुणं नाम सतां निपुणं कल्याणं विधातुः हरेः ऊतिम् ऊतिम् इत्यस्य अर्थः कः अभिप्रायविशेषम् इत्यर्थः अभिप्रायम् अथवा गतिं वा कश्चिदपि नावैति न जानाति यः कोऽपि न जानाति इति उच्यते ऊतिः अपि लीला अपि ऊतिः नाम अभिप्रायविशेषः अथवा लीलाः लीला लीलाः अथवा विशेषकार्याणि इत्यस्य अर्थः इदानीं भरतेन नाट्यशास्त्रं निर्मितं वर्तते नाट्यशास्त्रनिपुणः कश्चित् भवति तत्र नाट्यशास्त्रे किं करोति आङ्गिक अभिनयः वाचिकाभिनयः इत्यादि अभिनयप्रकाराः बहवः सन्ति ज्ञातं वा अत्र इदानीम् एवं क्रियते एवं नाट्ये एवं क्रियते चेत् अस्य कः अर्थः इदानीं भवान् न जानाति त्रिपताकाकरेणान्य इति त्रिपताकाकरे एवं क्रियते अथवा एवं क्रियते नाट्यमध्ये यदि एवं क्रियते अस्य अर्थः कः इति नाट्यशास्त्रं यः जानाति स एव वक्तुं शक्नोति अस्माकम् अन्येषां नाट्यशास्त्र अनभिज्ञानां तज्ज्ञानं न भवति यथा तद्वदेव ज्ञातं वा तद्वदेव अज्ञाः किं कुर्वन्ति मिथ्याज्ञानिनः किं कुर्वन्ति भगवतः वचनानि तथा मनसा
अथवा वचनैः मनसा यत् यत् सः वदति यद् यद् निर्माणं करोति तस्य रहस्यं किम् इति अज्ञानी कदापि न जानाति मिथ्याज्ञाने किमपि न जानाति इति उच्यते कश्चिदपि नावैति न जानाति कुतः सः कीदृशः सः कुमनीषी कुमनीषः मनीषः कुत्सितः कुत्सिता मनीषा यस्य सः कुमनीषः इति मूर्खः मूर्खः अर्थात् बुद्धिर्मनीषा दिशणा दीप्रज्ञाशी मुषी मतिः इति अमरकोशः बुद्धिः मनीषा दिशणा दीः प्रज्ञा मतिः बुद्धिः एतत् बुद्धिपर्यायवाचकशब्दाः एवं किल सिनानिम्स् अतः कुत्सिता मनीषा यस्य सः कुमनीषः अर्थात् मिथ्याज्ञानी इत्यर्थः जन्तुः अथवा कुमनीषः इत्यस्य अन्यः अर्थः वर्तते कृमिसदृशः जन्तुः इति पुनः अर्थः जायते पुनः जायमानः म्रियमाणः मिश्रबुद्धिः संसारी वा कुमनीषः इति उच्यते जायते म्रियते कः संसारी जीवः सोऽपि संसारी जीवोऽपि भगवतः स्वरूपं न जानाति अतः कुमनीषः इत्यस्य संसारी जीवो वा स्यात् सः कुमनीषः इति कुत्सितं कुमनीषः इति कुतः उच्यते चेत् कुत्सितम् अर्थात् प्रमाणविरुद्धं सर्वमिथ्यात्वं यः मनसा मन्यते न तु युक्त्या वक्तुं शक्यते सः कुमनीषः भवति ज्ञातं वा त्रयः अर्थः अतः मिथ्याज्ञानी अद्वैतवादी इत्यपि उच्यते तत्र अतः यतः कुत्सितं सर्वप्रमाणविरुद्धं जगन्मिथ्यात्वं यः वदति सः मनसा मन्यते किल युक्त्या वक्तुं न पारयति सः अतः सः कुमनीषः भवति सः कुमनीषः पुनः पुरुषः भगवता यद्यत् कृतमस्ति यद्यत् क्रियते यद्यत् करिष्यति तत्सर्वं न जानाति इति उच्यते अत्र न चास्य कश्चिन् निपुणं विदातुः अवैति जन्तुः कुमनीष ऊतिं कुमनीषः जन्तुः विदा न अवैति विदातुः किमपि न अवैति सः ऊतिं विदातुः ऊतिं न अवैति अत्र अन्वयः कथं भवति ज्ञातं वा अन्वयः कथं भवति इदानीं अन्वयः एवं वर्तते धातुः पुनः कः अर्थः अत्र अत्र श्लोके धातुः कः अर्थः पुनः किञ्चित् कुत्र धातुः धातुः शब्दः अत्र विदातुः भोः विदातुः इति वर्तते न तत्र न चस्य कश्चित् निपुणेन धातु भवतां ग्रन्थे विधातु निपुणं विधातुः एवम् अत्र प्रभुपाद ग्रन्थे धाता धातारो धातारः धातृ डु धान् धारण पोषणयोः धातृ धातृशब्दः अस्तु अस्तु धारणपोषणयोः यः धारणं करोति सः धाता कः भगवान् एव हरिः विदातुः कश्चित् अस्य विदातुः कश्चित् कुमनीषः जन्तुः निपुणम् ऊतिं न अवैति एवं किल अन्वयः अष्टम् अर्थात् अर्थज्ञानम् अभूत् किल कुमनीषः जन्तुः सः न जानाति भगवतः
कार्याणि न जानन्ति ऊतिम अभिप्रायम अभिप्रायम सतां निपुणं भद्रं विदातुः सतां निपुणं विदातुः इति इति ज्ञातव्यं सज्जनानां कृते निपुणं विदातुः अर्थात् निपुणं नाम कल्याणं कल्याणं सज्जनानां कृते कल्याणं यः करोति भगवान् हरिः सः एव विधाता तस्य ऊतिम् अभिप्राय विशेषम् अथवा ऊतिम् इत्यस्य गतिं ज्ञानम् अथवा चर्यां क्रियां वा कश्चिदपि न वैति न जानाति कीदृशः सः नामानि रूपाणि मनोवचोभिः सन्तन्वतः अस्य ज्ञातं वा नामानि रूपाणि मनोवचोभिः सन्तन्वतः नामानि एवं रूपाणि च सः करोति किल नामानि रूपाणि इत्यस्य अर्थः कः रूपाणि अवनस्मरण योग्यानि भगवतः रूपाणि सम्यक् तन्वतः विस्तारयतः मनोवचोभिः नामरूपात्मकं प्रभजन्तं सृजतः मनसापि सृजति वचसापि सृजति भगवान् एवञ्च मनोवचोभिः नामानि रूपाणि सन्तन्वतः अस्य निपुणं विदातुः कश्चित् कुमनीशः जन्तुः अस्य ऊतिं न अवैति कथं नटचर्याम् इव अग्नः यथा अग्नः नटचर्यां न जानाति न अवैति तथा इदानीं पद्मावती किमपि दुःखेन वर्तते पद्मावती किञ्चित् जानाति निद्रां करोमि नैव पुनः पुनः तत् श्रोतव्यं भवति अनन्तरं श्रूयताम् ओके हरये नमः अत्यन्तं श्रमः सञ्जातः प्रायः हरये नमः धन्यवादः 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 बहु सुन्दरं धन्यवादः हरे कृष्ण сколько у него